कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयतः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः सुन्दरभृगुः सुनयनः सुलालाडः सुकन्तरः।